शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्यन् नित्यं भक्ता पुरुषमव्ययम् ध्यायन् स्तवन्नमस्य यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृतभूतभेदभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवः स्थाणुर्भूतानिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः उषकाक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टास्तविरो ध्रुवः अग्राह्या शाश्वतः कृष्णो लोहिताच्च प्रदर्दनः प्रभूतस्त्रिक्कबुद्धाम पवित्रं मंगलं परं
ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः सरलं शर्म विश्वरेता प्रजाभवः अहत् संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युता वृषा कवीरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बहुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्ताणुर्वरारोहो महातपा स्वर्गः सर्वविद्भानुर्विचक्षेणो जनार्दनः वेदो विद्व्यङ्गो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दष्टा चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्र वामन प्रांशुर्मोघः सुचिरुर्जिता अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वेद्या सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् मेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभासुतपा पद्मनाभः प्रजापतिः अमृत्यो सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मर्षणः शास्ता विशुद्धात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुधारधिः अग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्नि नीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधिक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुषिः सिद्धार्था सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्विश्वपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्तः सुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपव्यहद्रूपः शिविविष्टः प्रकाशनः ओजस्तेजोधुतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृशो व्यक्तरूपस्य सहस्रजिदनन्तजेत्
इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासुवानुजः अपां निधिर्दिष्टान् प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर्राजदेवो पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षिरुद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवः शोभणो देवः श्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः स्वस्थानः स्थानदो ध्रुवः परद्धि परमस्पष्टः तुष्टः पुष्टः सुवीक्षणः रामो विरामो विरजो मार्गो नेयो नयोन्नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मिदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो वाक्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णस्ताविष्टो भूर्धर्मयूपो महानखः नक्षत्रनेमिर्नक्षत्री समः सामः समीहनः यज्ञयज्ञो महेजस्य क्रतुः सत्रसतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वपशो वापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्तधर्मचिद्धर्मी सत्सत्सक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिदेवी स्वस्थस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तर गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरजित्पुरुषोत्तमः विनियोजय सप्तसन्धो दासार्ह शाश्वतां पतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भो निन्धिरन्तात्मा मदो दधिशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतानकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वारणो वृक्षः उशराक्षो महामना भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः
सहिष्णुगतिसत्तमः सुन्धवाखण्डपरशुर दारुणो दरुणप्रदः दिवस्पृक् सर्वदिग्व्यासो वासस्पतयो निजः त्रिसामासामगासाम निर्वाणं भेषसां विशाख संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणा शुभाङ्गः शान्तिदा सृष्टा कुमुदः कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो विषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकिच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीभृताम्बरः श्रीधः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकस्त्रयाश्रयः स्वक्षः स्वज्ञः सदानन्दो नन्दर्ज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुर्निशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मार्चः कुम्भ विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिन्यः वीरः सौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्ताकृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्म महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कीर्तिः सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासासुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोत्थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिः अव्यक्ता सतमूर्तिः सदाननः एको नैकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथ माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गः सन्दनाङ्गदी वीरः विषमः शून्यो धृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सप्तमेधाधराधरः तेजो वृषो धृतिधरः सर्वशास्त्रभिताम्बरः व्यग्रहो न्यग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वादसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दु रक्षोभ्यः सर्वभागेश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः प्रजन्यः पावनो नीलः अमृतासोऽमृतबभुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः
शत्रुचिच्छत्रुतापनः न्यग्रोधो चारुणान्धिनिषूदनः सहस्रार्चिः सप्तजिह्वा सप्तधा सप्तवाहना अमूर्तिरनघोचिन्तो भयकृत भयनाशनः अणुर्बृहत्कृशस्तूलो गुणभृन्निगुणोर्महान् अधृतः स्वधृतः स्वास्यः प्राङ्गवंशो वंशवर्धना भारभृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रवणः सामः सुवर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दमयता दमः अपराजितः सर्वशः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियाहोरः प्रियकृत्प्रीतिवर्धना विहाय सद्गतिर्ज्योतिः सुरुचिर्हुद्भुग्विभुः रविर्विरोचनः सूर्यः सवितारविरोचनः अनन्तो हुद्भुग्भोक्ता सुगतो नगदोग्रजः अनुकृष्णा सदामर्षि लोकधिष्ठानमद्भुतः सनात् सनातनतमः कपिलः कविरव्ययः स्वस्तितः स्वस्तके स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरुद्रः कुण्डली चक्री विक्रमयोर्जित शासनः सप्ताधिकः सप्तशः शिशिरः सर्वरीकरः अक्रूरा फेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः परिवस्थितः अनन्तरूपो अनन्ताश्रीर्जितमन्युर्भयापः चतुरस्थो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहास प्रजागरः ऊर्ध्वः सत्त्वधाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तद्विदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपते यज्वा यज्ञाङ्ग्यो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत यज्ञुह्य मन्वन्नाद एव च आत्मयोनि स्वयं जातो वैखायनः सामगायनः देवकी नन्दनः सृष्टा सिद्धीशः पापनाशनः संघभृन्दकी चक्री सारंगधन्वागदाधरः रथांगवाणी रक्षोभ्य सरप्रहणायुध इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानां मशेषेण प्रकीर्तितां य इदं शृणुयात् नित्यं यस्यापि प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुन्नेह च मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चात्रमाप्नुयात् कामानमाप्नुयात् कामे प्रजार्थीमाप्नुयात् प्रजां भक्तिमान्या सदोत्थाय श्रुतिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलान् श्रेयमाप्नोति श्रेयः प्राप्नोमनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाणतिरत्यासु पुरुषः पुरुषोत्तमः स्तवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः
सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजरा व्याधि भयं नैवोपजायते इवं स्तवमधीयानां श्रद्धा भक्ति समन्वितः युज्येतात्मसुख शान्ति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च वात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे द्यौः चन्द्रार्क नक्षत्र खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विवृतानि महात्मनः ससुरासुर गन्धर्वं शैलक्षुर्गराक्षसं जगद्वसेन वर्तेदं कृष्णस्य च चराचरम् इन्द्राणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारः प्रथमं प्रनिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाः शस्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः स्त्रीलोकान् व्याप्तभूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवन् भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेद पुरुषः श्रेयः प्राप्तं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभराप्ययं भजन्ते पुरुषराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवम् ॐ तत्सदिति स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रविष्णवे वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्यं नित्यं भक्ता पुरुषमव्ययम् ध्यायन् स्तवन्नमस्य यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य
जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृतभूतभेदभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवः स्थाणुर्भूतानिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः उषकाक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टास्तविरुध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताच्च प्रदर्दनः प्रभूतस्त्रिक्तबुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहत् संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युता वृषा कवीरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बहुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्ताणुर्वरारोहो महातपा स्वर्गः सर्वविद्भानुर्विचक्षेणो जनार्दनः वेदो विद्व्यङ्गो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दष्टा चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्र वामन प्रांशुर्मोघः सुचिरुर्जिता अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वेद्या सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमान् मेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्गमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभासुतपा पद्मनाभः प्रजापतिः अमृत्यो सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मर्षणः शास्ता विशुद्धात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुधारधिः अग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा
सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्नि नीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधिक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुषिः सिद्धार्थ सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्विश्वपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्तः सुतिसागरः शुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपव्यहद्रूपः शिविविष्टः प्रकाशनः ओजस्तेजोधुतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृशो व्यक्तरूपस्य सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासुवानुजः अपां निधिर्दिष्टानप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर्राजदेव पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्जृद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवः शोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः स्वस्थानः स्थानदो ध्रुवः परद्धि परमस्पष्टः तुष्टः पुष्टः सुवीक्षणः रामो विरामो विरजो मार्गो नेयो नयोन्नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मिदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो वाक्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णस्ताविष्टो भूर्धर्मयूपो महानखः नक्षत्रनेमिर्नक्षत्री समः सामः समीहनः यज्ञयुज्यो महेजस्य क्रतुः सत्तसतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वपशो वापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः
धर्म गुप्त धर्म के धर्मी सद सत सक्षरमक्षरम अविज्ञाता सहस्रांशुर विधाता कृतलक्षणः गभस्ति देवी स्वस्थस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तर गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरजित्पुरुषोत्तमः विनियोजय सप्तसन्धो दासार्ह शाश्वतां पतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भो निन्धीरन्तात्मा मदो दधिशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतानकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वारणो वृक्षः उशराक्षो महामना भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहस्रगतिसत्तमः सुन्धवाखण्डपरशुर दारुणो दरुणप्रदः दिवस्पृक् सर्वदिग्व्यासो वासस्पतयो निजः त्रिसामासामगासाम निर्वाणं भेषसां विशाख संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदा सृष्टा कुमुदः कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो विषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकिच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीभृताम्बरः श्रीधः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकस्त्रयाश्रयः स्वक्षः स्वज्ञः सदानन्दो नन्दर्ज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा सत्कीर्तिछिन्नसंशयः उदीर्णः सर्वतश्चक्षुर्निशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मार्चः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिन्यः वीरः सौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्ताकृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्म महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कीर्तिः सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासासुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोत्थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिः अव्यक्ता सतमूर्तिः सदाननः एको नैकः सवः कः किं यत्तत्पदमनुत्तमम्
लोकबन्धुर्लोकनाथ माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गः चन्दनाङ्गदी वीरः विषमः शून्यो धृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सप्तमेधाधराधरः तेजो वृषो धृतिधरः सर्वशास्त्रभिताम्बरः व्यग्रहो न्यग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वादसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दु रक्षोभ्य सर्वभागेश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः प्रजन्यः पावनो नीलः अमृतासोऽमृतबभुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुदापनः नग्रोधो चारुरान्धिनिषूदनः सहस्रार्चिः सप्तजिह्वा सप्तधा सप्तवाहना अमूर्तिर्नघोचिन्तो भयकृत भयनाशनः अणुर्बृहत्कृशः स्थूलो गुणभृन्निगुणोर्महान् अधृतः स्वधृतः स्वास्यः प्राङ्गवंशो वंशवर्धना भारभृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रवणः सामः सुवर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दमयतादमः अपराजितः सर्वशः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियाहोरः प्रियकृत्प्रीतिवर्धना विहाय सद्गतिर्ज्योतिः सुरुचिर्हुद्भुग्विभुः रविर्विरोचनः सूर्यः सविता रविरोचनः अनन्तो हुद्भुग्भोक्ता सुगतो नगदोग्रजः अनुकृष्णा सदा मर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कविरव्ययः स्वस्तिदः स्वस्तके स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरुद्रः कुण्डली चक्रे विक्रमयोर्जित शासनः सप्ताधिकः सप्तशः शिशिरः सर्वरीकरः अक्रूरः फेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः परिवस्थितः अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापः चतुरस्थो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहास प्रजागरः ऊर्ध्वसत्वधाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तद्विदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपते यज्वा यज्ञाङ्ग्यो यज्ञवाहन यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत यज्ञुह्य मन्वन्नाद एव च आत्मयोनि स्वयं जातो वैखायनः सामगायनः देवकी नन्दनः सृष्टा सिद्धीशः पापनाशनः संघभृन्दन्दकी चक्रे सारङ्गधन्वा गदाधरः
रथाङ्गपाणिरक्षोभ्य शरप्रहणायुधौ इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानां मशेषेण प्रकीर्तितां य इदं शृणुयात् नित्यं यस्यापि प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुन्नेह च मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चात्रमाप्नुयात् कामानमाप्नुयात् कामे प्रजार्थीमाप्नुयात् प्रजाम् भक्तिमान्या सदोत्थाय श्रुतिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलान् श्रेयमाप्नोति श्रेयः प्राप्नोमनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाणतिरत्यासु पुरुषः पुरुषोत्तमः स्तवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजरा व्याधि भयं नैवोपजायते इवं स्तवमधीयाना श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च वात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे जौः चन्द्रार्क नक्षत्र खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विवृतानि महात्मनः ससुरासुर गन्धर्वं शैलक्षुर्गराक्षसं जगद्वसेद वर्तेदं कृष्णस्य सचराचरम् इन्द्राणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारः प्रथमं प्रतिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाः शस्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः स्त्रीलोकान् व्याप्तभूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवन् भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेद पुरुषः श्रेयः प्राप्तं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभराप्ययं भजन्ते पुरुषराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ तत्सदिति स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रविष्णवे वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् भीष्म उवाच
जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्यं नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तवन्नमस्य यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृतभूतभेदभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवः स्थाणुर्भूतानिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः उषताक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टास्तविरुध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षा प्रदर्दनः प्रभूतस्त्रिक्तबुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः सरलं शर्म विश्वरेता प्रजाभवः अहत् संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युता वृषा कवीरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बहुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्ताणुर्वरारोहो महातपा स्वर्गः सर्वविद्भानुर्विचक्षेणो जनार्दनः वेदो विद्व्यङ्गो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूः
चतुर्दष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्र वामन प्रांशुर्मोघः सुचिरुर्जिता अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वेद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमान् मेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्गमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभासुतपा पद्मनाभः प्रजापतिः अमृत्यो सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मर्षणः शास्ता विशुद्धात्मा सुरार्यः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषहस्रग्वी वाचस्पतिरुधारधिः अग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः संवर्तको वह्नि नीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधिक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुषिः सिद्धार्था सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्विश्वपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्तः सुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपव्यहद्रूपः शिविविष्टः प्रकाशनः ओजस्तेजो धुतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृशो व्यक्तरूपस्य सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासुवानुजः अपां निधिर्दिष्टानप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर्राजदेवो पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्जृद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवः शोभणो देवः श्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः स्वस्थानः स्थानदो ध्रुवः
परद्धि परमस्पष्टः तुष्टः पुष्टः सुवीक्षणः रामो विरामो विरजो मार्गो नेयो नयोन्नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मिदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो वाक्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णस्ताविष्टो भूर्धर्मयूपो महानखः नक्षत्रनेमिर्नक्षत्री समः सामः समीहनः यज्ञयुज्यो महेजस्य क्रतुः सत्तसतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वपशो वापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्तधर्मचिद्धर्मी सत्सत्सक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिदेवी स्वस्थस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तर गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरजित्पुरुषोत्तमः विनियोजय सप्तसन्धो दासार्ह शाश्वतां पतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भो निन्धीरन्तात्मा मदो दधिशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतानकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तः शक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वारणो वृक्षः उशराक्षो महामना भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहस्रगतिसत्तमः सुन्धवाखण्डपरशुर्दारुणो दरुणप्रदः दिवस्पृक् सर्वदिग्व्यासो वासस्पतियो निजः त्रिसामासामघासाम निर्वाणं भेषशाम्भिषाक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदा सृष्टा कुमुदः कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो विषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकिच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीभृताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकस्त्रयाश्रयः स्वक्षः स्वज्ञः सदानन्दो नन्दर्ज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा सत्कीर्तिछिन्नसंशयः उदीर्णः सर्वतश्चक्षुर्निशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मार्चः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिन्यः वीरः
सौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपाल कामी कान्ताकृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्म महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रम् स्तुतिः स्तोतारणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कीर्तिः सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासासु यामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोत्थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिः अव्यक्ता सतमूर्तिः सदाननः एको नैकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथ माधवो भक्तवत्सलः स्वर्णवर्णो हेमाङ्गो वराङ्गः सन्दनाङ्गदी वीरः विषमः शून्यो धृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सप्तमेधाधराधरः तेजो वृषो धृतिधरः सर्वशास्त्रभिताम्बरः व्यग्रहो न्यग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वादसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दु रक्षोभ्य सर्वभागेश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः प्रजन्यः पावनो नीलः अमृतासोऽमृतबभुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुदापनः नग्रोधो दुम्बरवस्तश्चारुणान्धिनिषूदनः सहस्रार्चिः सप्तजिह्वा सप्तधा सप्तवाहना अमूर्तिरनघोचिन्तो भयकृत भयनाशनः अणुर्बृहत्कृशः स्थूलो गुणभृन्निगुणोर्महान् अधृतः स्वधृतः स्वास्यः प्राङ्गवंशो वंशवर्धना भारभृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रवणः सामः सुवर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दमयतादमः अपराजितः सर्वशः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियाहोरः प्रियकृत्प्रीतिवर्धना विहाय सद्गतिर्ज्योतिः सुरुचिर्हुद्भुग्विभुः रविर्विरोचनः सूर्यः सवितारविरोचनः अनन्तो हुद्भुग्भोक्ता सुगतो नगदोग्रजः अनुकृष्णा सदामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कविरव्ययः स्वस्तिदः स्वस्तके स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरुद्रः कुण्डली चक्री
विक्रम्योर्जितशासनः सप्ताधिकः सप्तशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः परिवस्थितः अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापः चतुरस्थो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहास प्रजागरः ऊर्ध्वसत्वधाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तद्विदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपते यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत यज्ञोह्य मन्वन्नाद एव च आत्मयोनि स्वयं जातो वैखायनः सामगायनः देवकी नन्दनः सृष्टा सिद्धीशः पापनाशनः संघभृन्दकी चक्री सारंगधन्वागदाधरः रथांगपाणि रक्षोभ्य सरप्रहणायुध इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानां मशेषेण प्रकीर्तितां य इदं शृणुयात् नित्यं यस्यापि प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुन्नेह च मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चात्रमाप्नुयात् कामानमाप्नुयात् कामे प्रजार्थीमाप्नुयात् प्रजाम् भक्तिमान्या सदोत्थाय श्रुतिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रेयमाप्नोति श्रेयः प्राप्नोमनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाणतिरत्यासु पुरुषः पुरुषोत्तमः स्तवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजरा व्याधि भयं नैवोपजायते इवं स्तवमधीयाना श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च वात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे जौः सचन्द्रार्क नक्षत्र खं दिशो भूर्महो दधिः वासुदेवस्य वीरेण विवृतानि महात्मनः ससुरासुर गन्धर्वं शैलक्षुर्गराक्षसं जगद्वसेद वर्तेदं कृष्णस्य सचराचरम् इंद्राणी मनोबुद्धि सत्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारः प्रथमं प्रतिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च
वेदाः शस्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः स्त्रीलोकान् व्याप्तभूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवन् भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेद पुरुषः श्रेयः प्राप्तं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभरात्मयं भजन्ते पुरुषराक्षं न ते यान्ति पराभवं ॐ तत्सदिति।